परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं वक्षे कवचमुत्तमम् सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायात् देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालये नामकं कर्म साफल्यं न प्रयच्छतु ययेतत् वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन् नित्यं मृत्युं तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्।